श्रीमन्नारायणीयं दशकम् 83 रामेऽथ गोकुलगते प्रमदाः प्रसक्ते पूतानुपेय यमुना दमने मदान्धे स्वैरम् समारमति सेवकवादमूढो दूतम् न्ययुक्त तव पौण्ड्रक वासुदेवः नारायणोऽहमवतीर्ण इहास्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणम् व्रजमामिति त्वाम् दूतो जगाद सकलैर्हसितः सभायाम् दूतेऽथ यादवति यादव सैनिकैस्त्वम् यातो ददर्शिथ वपुः किल पौण्ड्रकीयम् तापेन वक्षसि कृताङ्कमनल्पमूल्य श्रीकौस्तुभम् मकरकुण्डलपीतचेलम् कालाय संनिज सुदर्शनमस्य तोऽस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षम् जगर्तिथममर्तिथ चास्य सेनाम् तन्मित्रकाशिपशिरोऽपि चकर्थकाश्याम् जाल्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरम् सः सायुज्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतम् कथमित्यवेयात् काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः शर्वम् प्रपूज्य भवते विहिताभिचारः कृत्यानलङ्कमपि बाणरणातिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत् तालप्रमाणचरणामखिलम् दहन्तीम् कृत्याम् विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वम् पार्श्वस्थमाशु विससर्जिथ कालचक्रम् अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हाहेति विद्रुतवती खलु घोरकृत्या रोषात्सु दक्षिणमदक्षिणचेष्टितम् तम् पुप्लोषचक्रमपि काशीपुरीमधाक्षीत् स खलु द्विविधो रक्षो घाते कृतोपकृतिः पुरा तव तु कलया मृत्युम् प्राप्तुम् तदा खलताम् गतः नरकसचिवो देशक्लेशम् सृजन्नगरान्तिके झटिति हलिना युध्यन्नद्धा उपाततलाहतः साम्बम् कौरव्यपुत्री हरणनियमितम् सान्त्वनार्थी कुरूणाम् यातस्तद्वाक्यरोषो धृतकरिनगरो मोचयामास रामः ते घात्याः पाण्डवेयैरिति यद्कृतनाम् नाम च स्वम् तदानीम् तम् त्वाम् दुर्बोधलीलम् पवनपुरपते तापशान्त्यै निषेवे श्रीहरये नमः।